इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। पंचसैनिकाः टैंक इति सैन्यवाहनदुर्घटनायां वीरगतिम् अलभन्। रक्षामन्त्री राजनाथ सिंहश्च शोकं प्रकटितवान्। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातः 11 वादने मनोगतं प्रस्तोष्यति। वार्षिकी अमरनाथ यात्रा उभाभ्यां मार्गाभ्यां पहलगाम बाल्टाल इत्येताभ्यां समारब्धा। प्रधानमन्त्रिणा च यात्रिणः वर्धापिताः। भारतीय ऋतुविज्ञान विभागेन प्रोक्तं यत् दक्षिण-पश्चिम वर्षा सम्प्रति उत्तरभारतस्य कतिपयभागेषु प्रवर्धते, अपि च भारतीय क्रीडकौ दिया पराग चित्तले, यशस्विनी घोरपाडे च ट्यूनीशिया देशे विश्व टेबल टेनिस इति प्रतियोगितायाः अन्तिमचक्रं सम्प्राप्तवत्यौ। अथ वार्ताः विस्तरेण। लद्दाख क्षेत्रे एकस्मिन् युद्धाभ्यासोपक्रमे टैंकाख्ये युद्धोपकरणात्मके वाहने संजाते संकटे पंचसैनिकाः वीरगतिम् अलभन्। अभ्यासोपक्रमे आकस्मिकरूपेण आगतेन जलाप्लावेन दुर्घटनेयं जाता, यत्र टैंकाख्यं वाहनं श्योक इति नद्यां पतितम्। प्रकरणेऽस्मिन् शोकं प्रकटयन् रक्षामन्त्री राजनाथ सिंहः उक्तवान् यत् देशवासिनः वीरसैनिकानाम् अनुकरणीयां सेवां कदापि न विस्मरिष्यन्तीति। प्रधानमन्त्री नरेन्द्र मोदी श्वः प्रातः 11 वादने आकाशवाण्यां मन की बात इति मनोगतं कार्यक्रमे देश-विदेशजनैः सह स्वविचारं स्थापयिष्यति। कार्यक्रमोऽयं 11-तमः वर्तते। कार्यक्रमोऽयं सर्वेषु प्राशासनिक प्रसारतन्त्रेषु सर्वासु प्रायः लोकभाषासु च प्रसारयिष्यते। हिमालयस्य उन्नतपर्वतशृङ्खलायाः कश्मीरघाट्यां श्री अमरनाथस्य पवित्रगुहामन्दिरस्य वार्षिकतीर्थयात्रा अद्य औपचारिकरूपेण समारब्धा। 52 दिनान्तं यावत् प्रचाल्यमानेयं यात्रा अस्य वर्षस्य अगस्तमासस्य 29 दिनाङ्के श्रावणपूर्णिमायाः शुभावसरे समाप्तिं यास्यति। श्री अमरनाथ यात्रायाः द्वितीयः समूहः यो हि अद्य प्रातः जम्मोः आधारशिबिरात् प्रस्थितः, अद्यापराह्णे कश्मीरघाटीं प्रविष्टश्च। सम्प्राप्तसूचनानुसारि प्रथमसमूहतः 3सहस्राधिकैः यात्रिभिः पवित्रगुहायां भगवतः अमरनाथस्य दर्शनं विहितमिति पूर्वसूचना वर्तते। अद्य दर्शनकर्तारः अधिकांशयात्रिणः उदग्रसेवाधारिणः आसन्निति सूचनास्ति। दृढसुरक्षासंरक्षणे प्रतिवर्षं जायमानायाः अस्याः अमरनाथयात्रायाः द्वौ मार्गौ स्तः। अनन्तनागजनपदीयः पारम्परिकः 48 किलोमीटर परिमाणात्मिकः सुदीर्घश्च नूनवान पहलगाम मार्गः, गांदरबल जनपदीयश्च 14 किलोमीटर परिमाणात्मिकः लघु परम उन्नत बाल्टाल मार्गश्च। पवित्र अमरनाथ यात्रायाः शुभावसरे श्रीमता मोदिना एकस्मिन् सामाजिक संदेश प्रसारतन्त्रजाले प्रसारिते सन्देशे तीर्थयात्रिणः वर्धापिताः, शुभाशंसिताश्च। श्रीमोदी उक्तवान् यत् बाबा बर्फानी इत्यस्य भगवतः शङ्करस्य दर्शनपूजाभ्यां सन्नद्धेयं यात्रा भक्तेषु अप्रतिम ऊर्जायाः सञ्चारो विदधतीति। सः अपेक्षितवान् यत् भगवतः शङ्करस्य शुभाशीर्वादैः समेषां भक्तानां स्वस्तिरस्त्विति। गृहमन्त्रिणा अमितशाहेन च भक्तान् प्रति शुभकामनाः प्रयच्छता उक्तं यत् श्री अमरनाथ यात्रा भारतीय संस्कृतेः पारम्परिकतायाः निरन्तरतायाश्च शाश्वतप्रतीकास्तीति। तेनोक्तं यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे प्रशासनं श्रद्धालूनां सुरक्षित सुगम सुखद यात्रायै च प्रतिबद्धमस्तीति।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन AIR चलदूरभाषीय तंत्रांशे अपि उपलब्धो भविष्यति। भारतीय ऋतुविज्ञान विभागेन प्रोक्तं यत् दक्षिण पश्चिम वर्षा सम्प्रति राजस्थान, पश्चिमी उत्तरप्रदेश, हरियाणा, दिल्ली, मध्यप्रदेशस्य अवशिष्टभागेषु, छत्तीसगढ़, पश्चिम बंगाल, झारखंड, बिहारस्य कतिपयभागेषु च प्रवर्धते। विभागेनोक्तं यत् अद्य हिमाचल प्रदेश, उत्तराखंड, हरियाणा, चंडीगढ़, दिल्ली, उत्तरप्रदेश, पूर्वी राजस्थान, मध्यप्रदेश, ओडिशा, कोंकण, गोवा, मध्य महाराष्ट्रस्य कतिपयभागेषु च भूरिशः वर्षायाः संभावना वर्तते। जनतादल यूनाइटेड इत्यनेन अद्य राज्यसभा सांसदः तथा दलस्य नेता संजय झाः दलस्य राष्ट्रिय कार्यकारी अध्यक्षत्वेन नियुक्तः। अवसरेऽस्मिन् जदयू सांसदाः, मन्त्रिणः, कार्यकारिणी सदस्याः, महासचिवाः, सचिवाः, राज्याध्यक्षाः च उपस्थिताः आसन्, यत्र दलस्य राष्ट्रिय कार्यकारी सभायां श्री झाः नियुक्तः। नियुक्तेः अनन्तरं प्रसारतन्त्रैः सह संलपन् श्री झाः अवदत् यत् बिहार राज्ये आगामि वर्षे विधानसभा निर्वाचनं मनसि निधाय दलस्य विस्तारे प्रयासः भविष्यति। पुनः एकवारं जनतादल संयुक्तस्य सर्वकारः निर्माणं भविष्यति इति प्रतिपादयन् सः उक्तवान् यत् सद्यः एव सम्पन्ने लोकसभा निर्वाचने NDA पक्षस्य प्रभावशालिनं प्रदर्शनं जनानाम् इच्छायाः प्रमाणम् अस्तीति सः अवदत्। श्री संजयः एतदपि घोषितवान् यत् जदयू अस्मिन् वर्षे झारखण्डे विधानसभा निर्वाचने अपि प्रतिस्पर्धां करिष्यति। इदानीं जदयूदलम् अपि बिहारस्य कृते केन्द्रसर्वकारात् विशेषसाहाय्यपुटकम् अयाचत्। दलस्य राष्ट्रिय कार्यकारिणी सभायाः अनन्तरं बिहारमन्त्री जदयू नेता च डॉक्टर अशोक चौधरी इत्यनेन उक्तं यत् बिहाराय विशेषसाहाय्यपुटकस्य अभ्यर्थना जदयू इत्यस्य पुरातनी अपेक्षा अस्ति। सः एतदपि अवदत् यत् लोकसभायां राज्यसभायां च दलनेतारः शीघ्रमेव प्रधानमन्त्रिणा नरेन्द्रमोदिना सह मिलित्वा स्वविषयं प्रस्तोष्यन्तीति। गृहमन्त्री अमित शाहेन उक्तं यत् राष्ट्रम् आपदा प्रबन्धनक्षेत्रे सर्वोत्तमरीत्या स्वीकुर्वदस्तीति। तेनोक्तं यत् NDRF इति राष्ट्रिय आपदुद्धारबलं सर्वदैव आपदायाः प्रसङ्गे शून्यहताहतस्य लक्ष्यं विदधाति। विजय इत्याख्यस्य पर्वतारोहणाभियानस्यावसरे भाषमाणः श्री शाहः उक्तवान् यत् साम्प्रतिके काले न केवलं भारते अपितु विश्वस्मिन् कुत्रापि आपदुद्धारस्य आवश्यकता भवति। राष्ट्राणि भारतीय आपदुद्धारदलस्य मुखापेक्षिणः भवन्ति। श्री शाहः उक्तवान् यत् परिस्थितिः कथमपि कठिनतरा स्यात्, परं यदि तत्र अस्मदापदुद्धारबलस्य एकोऽपि सदस्यः उपस्थितोऽस्ति चेत् संकटग्रस्तानां जनानां मनोबलम् अप्रतिमतया वरिवर्धितं भवति। अवसरेऽस्मिन् केन्द्रीय गृहसचिवः अजय कुमार भल्ला, NDRF इत्यस्य महानिदेशकः पीयूष आनन्दोऽपि उपस्थितः आसीत्। NDA इति राष्ट्रिय परीक्षासङ्घेन स्थगितानां निरस्तीभूतानां च परीक्षाणां नूतनतिथयः सन्ति घोषिताः। अद्य सन्ध्यायां बार्बाडोस् इत्यत्र पुरुषाणां 20-20 क्रिकेट विश्वचषकस्पर्धायाः निर्णायकान्तिमचक्रे भारतीयदलं दक्षिण अफ्रीकादेशीयेन दलेन सह क्रीडिष्यति। संघर्षोऽयं भारतीयसमयानुसारं रात्रौ 8:00 समारप्स्यति। उभे अपि दले अस्यां श्रृङ्खलायाम् अजेयभूते स्तः। भारतीयदलम् अस्यां श्रृङ्खलायाम् उत्कृष्टक्रीडाव्यवहारं प्रदर्शयदस्ति। बुमरा कुलदीपौ पूर्वस्मादेव कन्दुकप्रक्षेपणे उत्कृष्टतां व्यवहरन्तौ आस्तां। सम्प्रति अक्षरपटेलोऽपि तयोः साहाय्यं दक्षतया करोति। भारतीय क्रीडकौ दिया पराणचित्तले, यशस्विनी घोरपाडे च ट्यूनीशिया देशे विश्व टेबल टेनिस इति प्रतियोगितायाः अन्तिमचक्रं सम्प्राप्तवत्यौ।
ताभ्याम् उपान्त्यचक्रे दक्षिणकोरियादेशस्य यूसिप् किम सेयोंग जिन इति च युगलम् 11-4, 11-2, 11-2 अङ्कैः पराजितम्।